मुरली मोहन हरे मुकुंद, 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 मुरली मोहन हरे मुकुंद। इत्थं करस्वच्छ जलं पद्माकर सुगंधिना नरिषद्वायुना वादं सगो गोपालकोच्युतः। कुसुमित वनराजि सुष्मिभृङ्ग द्विजकुलकुष्ठ सरस्सरिन्महीद्रम् मधुपतिरवगाह्य चारयन् गाधा सग पशुपालबलश्चुगूजवीर्णम्। तद्रजस्त्रियाश्रित्य वेणुगीतं स्मरोदयम् काश्चित् परोक्षं कृष्णस्य सखीभ्योऽन्ववर्णयन्। तद्वर्णयितुमारब्धाः स्मरन्त्यः कृष्णचेष्टितं नाशकन् स्मरवेगेन विक्षिप्तमनसो नृप। बर्हापीठं नटवरवपुः कर्णयो कर्णिकारं बिभ्रद्वासगा कनककपिशं वैजयन्तीं च मालां रन्ध्रान्वेणोः अधरसुधया पूरयन् गोपबृन्दैः बृन्दारण्यं स्वपतरमणं प्राविशद्गीतकीर्तिः। इति वेणुरवं राजन्ने सर्वभूतमनोहरम् श्रुत्वा व्रजस्त्रियः सर्वाः वर्णयन्त्योभिरेमिरे। गोप्यवूचु अक्षण्वदां फलमिदं न परं विदामः सख्यप्रसूननुविवेश यतोर्वयस्यैः वक्त्रं व्रजेश सुतयोरनुवेणुजुष्टम् यैर्वानिपीतमनुरक्त कटाक्षमोक्षम् शूतप्रवाळबर्गस्तबकोत्पलाब्ज मालानुवृत्तपरिधान विचित्रवेषम् मध्ये विरेजतुरणम् पशुपालगोष्ठ्याम् रङ्गे यथा नटवरम् क्व च गायमानौ। गोप्य किमाचरदयम् कुशलं स्म वेणुः दामोदरादरसुधामपि गोपिकानां भुङ्क्ते स्वयं यदवशिष्टरसं हृदिन्यो हृष्यत्वचोऽश्रुमुमुचुस्तरवो यतार्यः। बृन्दावनं सखि भुवो वितनोति कीर्तिम् यद्देवकी सुतपदाम्बुज लब्धलक्ष्मी गोविन्द वेणुमनुमत्तमयोरनृत्यम् प्रेक्षादृशान्वपरधान्य समस्तसत्त्वम् धन्यास्म मूढमदयोऽपि हरिण्ययेत यानन्दनन्दनमुपात्त विचित्रवेषम् आकर्ण्य वेणुरणितं सग कृष्णसारागम् पूजां ददुर्विरचितां प्रणयावलोकैः कृष्णं निरीक्ष्य वनितोत्सवरूपशीलम् श्रुत्वा च तत्कुणितवेणुविचित्रगीतम् देव्यो विमानगतय स्मरनुन्नसारा भ्रस्यत्प्रसूनकबरामुमुगुर्विनीव्यः। गावश्च कृष्णमुखनिर्गतवेणुगीत पीयूषमुक्तविदकर्ण पुटैति पञ्चः शावास्नुतस्तनवयः कबलास्मदस्तुगु। गोविन्दमात्मनि दृशाश्रुकला स्पृशन्त्यः प्रायो बदम्ब विगगामुनयो वनेऽस्मिन् कृष्णेक्षितं ददुदिदं कलवेणुगीतम् आरुह्य ये द्रुमभुजान् रुचिरप्रबालान् शृण्वन्त्यमीलितदृशो विकतान्यवाचक नद्यस्तदा तदुपदार्य मुकुन्दगीत मावर्तलक्षितमनोभव भग्नवेगाः आलिङ्गनस्तगितमुर्विभुजैर्मुरारे गृह्णन्ति पादयुगलं कमलोपहाराग दृष्ट्वा तपे व्रजपशुं सगरामगोपैः सञ्चारयन्तमनुवेणु मुदीरयन्तं प्रेम प्रवृद्ध उदित कुसुमावलीभिः सख्युर्व्यतास्ववपुषाम्बुदातपत्रम् पूर्णाः पुलिन्द्यगुरुगाय पदाब्जराग श्रीकुङ्कुमेन दयितां स्तनमण्डितेन तद्दर्शनस्मररुजस्तृणरूषितेन लिम्पन्त्य आननकुचेषु जगुस्तदादिम् हन्तायमद्रिरबलाहरिदासवर्यो यद्रामकृष्णचरणस्पर्शप्रमोदगां मानं तनोति सगोकर्णयोस्तयोरिति पानीयसूयपसकन्दरकन्दमूलैः गागोपकैरनुवनं नयतोरुदार वेणुस्वनैकलपदै तनुभृत्सु सख्यहाम् अस्पन्दनं गतिमतां पुलकस्तरूणां निर्योगपाशकृतलक्षणयोर्विचित्रम् एवं विदा भगवतो या बृन्दावनचारिणः वर्णयन्त्योमितो गोप्यः क्रीडास्तन्मयता ययुः। सुंदरराज प्रभु की, शांगराज प्रभु की, जय शौरिराज प्रभु की, जय रंगराज प्रभु की, जय वरदराज प्रभु की, जय वेंकटराज प्रभु की, जय सुंदरराज प्रभु की, प्रभु की, राज प्रभु की, सुंदरराज प्रभु।